श्रीगुरुभ्यो नमः हरिः ओं गणपती नवः मनोच्छवमारुदतुल्ल्यवेकम् जितेन्द्रियं वरिष्ठम् वातात्मजं वानरयोदमुख्यम् श्रीरामदूतं शिरसा नमामि रामाय रामभद्राय राम रामचन्द्राय वेदसे रघुनाथाय नाताय सीताय पतये नमः जानकी रामपट्टाभिराम श्रीराम राम रामतः श्री राम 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 श्रीमद् रामचन्द्रस्वामिने नमः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् चायामार्ताण्डसम्भूतं तन्नमामि शनेश्चरम् नीलवर्णं नीलमाल्याम्बरदरं नीलगन्धानुलेपनम् श्रीं शं शनेश्चरम् ನಮಾಮಹಂ ಹಾರ್ನಹಳ್ಳಿಯ ಛಾಯಾನಗರದ ಶನೇಶ್ಚರಣ ಸಾನಿಧ್ಯಕ್ಕೆ ಆಗಮಿಸಿರತಕ್ಕಂಥ ಭಕ್ತ ಸಾಗರಕ್ಕೆ ಸಾಂಬ ಸದಾಶಿವನ ಸಂಪೂರ್ಣ ಅನುಗ್ರಹ ಆಗಲಿ ಅಂತ ನಾನು ಭಗವಂತನ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತೇನೆ ನಮ್ಮ ಹಿಂದೂ ಧರ್ಮ ನಮ್ಮ ಸನಾತನ ಧರ್ಮ ಇನ್ ಅನ್ನೋದನ್ನ ನಾವು ಆಲೋಚನೆ ಮಾಡ್ಬೇಕಿಲ್ಲಿ